तेन देवा अयजन्ता साध्या ऋषयश्च ये स्वाहा तस्मात् यज्ञात् सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागश्चक्रे वायव्यानारण्यान् ग्राम्याश्च ये स्वाहा तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत स्वाहा तस्मादश्वा अजायन्त एके चोभयाततः गावो हजग्निरे तस्मात् तस्माज्जाता अजावय स्वाहा यत्पुरुषं यदधुः कतिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते स्वाहा ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागं शूद्र अजायत स्वाहा चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत स्वाहा नाभ्या आसीदन्तरिक्षं शीर्ष्णोत्य